बलायाभिषिञ्चामि देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्यां पोष्णो हस्ताभ्याम् इन्द्रस्येन्द्रियेण श्रियंशसे बलायाभिषिञ्चामि अर्यमणं बृहस्पतिमिन्द्रं दानाय चोदय वाचं विष्णुगुं सरस्वतीगुं सवितारं च वाजिनं सोमगुं राजानं वरुणमग्निमन्वारभामहे आदित्यान् विष्णुगुं सौर्यं ब्रह्माणं च बृहस्पतिं देवस्य त्वा वैश्वदेवो वा अश्वः नानादेवत्याः पशवो भवन्ति अश्वस्य सर्वत्वाय नानारूपा भवन्ति तस्मान्नानारूपाः पशवः बहुरूपा भवन्ति तस्मारत्नेरशना भवति 12 मासाः संवत्सरः संवत्सरमेवावरुन्धे मौञ्जे भवति ऊर्ग्वै मुञ्जाः ऊर्जमेवावरुन्धे चित्रा नक्षत्रं भवति चित्रं वा एतत्कर्म यदश्वमेधः समृद्ध्यै सोमो वा एतस्य राज्यमादत्